ఓం శ్రీ మహాగణాధిపతి నమ శ్రీ గురుభ్యో నమ శ్రీమాపే నమ సర్వదేవకృత లక్ష్మీ స్తోత్రం ఇది స్వయంగా దేవతలందరూ కలిసి వైకుంఠంలోని లక్ష్మీ రూపాల్ని చూస్తూ చేసిన స్తోత్రం దీని నిత్య పఠనం లేదా శ్రవణం వలన అపారమైన ఐశ్వర్యం కలుగుతుంది పెళ్లి మగపిల్లలు పట్టిస్తే మంచి భార్య లభిస్తుంది సంతానం లేని వాళ్లకు సంతానం కలుగుతుంది ఈ విషయాలన్నీ కూడా మనం ఈ స్తోత్రంలోనే వినగలం మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసి పెట్టాను వాటిని విని భగవంతుని కృపకు కండి వివిధ రకాల ప్రయోజనాలను పొందండి థ్యాంక్ యూ సర్వదేవకృత శ్రీ లక్ష్మీ స్తోత్రం క్షమాశీలే పరాత్పరే शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत् सर्वं मृततुल्यं च निष्फलं सर्वसम्पत्स्वरूपात्वं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवी स्वर्ग्यधिदेवी त्वं त्वत्कलाः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोदे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मत्यलक्ष्मीश्च भूतले वैकुण्ठे च महालक्ष्मीर्देवदेवी सरस्वती गङ्गा चतुलसीत्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणाधिदेवीत्वं गोलोके राधिका स्वयं रासे रासेश्वरि त्वं च बृन्दावनवने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने चुतशृङ्गे च सुन्दरी पद्मावती पद्मवने मालती मालती वने कुन्ददन्ती कुन्दवने सुशीला केतकी वने, के वने। कदम्बमालात्वं देवी कदम्बकाननेऽपि च राजगृहे गृहलक्ष्मीर्गृहे राज गृहे ग्रह इत्युक्त्वा देवताः सर्वाः मुनयो मनवस्तदा रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्ठतालुकाः इति लक्ष्मीस्तवं पुण्यं सर्वदेवै कृतं शुभं यः पठेत् प्रातरुत्थाय स वै सर्वं लभे ध्रुवम् अभार्यो लभते भार्याम् विनीतां सुसुतां सतीं सुशीलां सुन्दरीं रम्याम् अतिसुप्रियवादिनी पुत्रपौत्रवतीं शुद्धां कुलजां कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् भ्रष्टराज्यो लभेद्राज्यं भ्रष्ट श्रीर्लभते श्रियम् अथ बन्धुर्लभेद्बन्धुं धनभ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेद् ध्रुवम् सर्वमङ्गलदं स्तोत्रम् शोकसन्तापनाशनम् हर्षानन्दकरं शश्वद्धर्ममोक्षसुहृत्पदम् इति सर्वदेवकृतश्रीलक्ष्मीस्तोत्रं यदक्षरपदभ्रष्टं मात्रा हीनं यद्भवेत् तत्सर्वं क्षम्यतां देवी नारायणे नमोऽस्तु ते सर्वं श्रीकृष्णार्पणमस्तु